भक्तजनों, आपका हमारे चैनल दैविक मंत्र पर हार्दिक स्वागत है। प्यारे भक्तों, भगवान श्री हरि विष्णु इस जगत के पालनहार व धन के कारक माने जाते हैं। अगर आप अपने जीवन में आर्थिक संकट, नौकरी में बाधा व पारिवारिक कलह से जूझ रहे हैं, तो भगवान श्री हरि का यह मंत्र आपके लिए बहुत लाभकारी साबित हो सकता है। आपको सिर्फ इस विष्णु मंत्र को नियमित 108 बार जाप या श्रवण करना है। जब आप इस मंत्र को जाप करेंगे तो आपको इस मंत्र के सकारात्मक प्रभाव देखने को मिलेगा। भक्तजनों, इस मंत्र के प्रभाव से आपके घर परिवार में धन समृद्धि के साथ साथ वैभव और ऐश्वर्य की भी प्राप्ति होने लगती है। साथ ही व्यापार और नौकरी में आ रही रुकावट भी दूर होती है और उधार दिया हुआ पैसा भी आने लगता है। बस आपको नियमित इस विष्णु मंत्र को पूर्ण श्रद्धा व निस्वार्थ भाव से जाप या श्रवण करना है, क्योंकि ऐसी मान्यता है कि जिस भी घर में भगवान श्री हरि विष्णु जी की पूजा पाठ होती है, वहां माता लक्ष्मी का भी स्थायी वास होने लगता है। इसलिए भक्तजनों, इस महामंत्र का नियमित श्रवण अवश्य करें, लाभ अवश्य मिलेगा। भक्तजनों, आप जब भी इस मंत्र का जाप करें तो इस मंत्र को अपने मोबाइल में चलाकर पूरा होने तक सुने। तो आइए भक्तजनों, समय ना गवाते हुए इस मंत्र का श्रवण शुरू करते हैं। वीडियो पसंद आए तो वीडियो को लाइक, शेयर और चैनल को सब्सक्राइब करना बिल्कुल भी ना भूले। साथ ही कमेंट बॉक्स में जय श्री हरि लिखे, ताकि आपको भी भगवान श्री विष्णु और माता लक्ष्मी का आशीर्वाद प्राप्त हो सके। ॐ शान्तकारं भुजङ्गशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशम् विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशम् विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशम् विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशम् विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशम् विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशम् विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशम् विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशम् विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशम् विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशम् विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशम् विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशम् विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशम् विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशम् विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशम् विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशम् विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशम् विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशम् विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशम् विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्। ॐ शान्तकारं भुजङ्गशयनं पदं नाभं सुरेशम् विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गम्।